सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयोनीराप्रणस्वाघृतेन स्वाहा। विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य मागुंसुरे स्वाहा। फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिः प्रसूतास्तानो मुञ्चन्त्वगुंहस स्वाहा। ॐ याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिः प्रसूतास्तानो मुञ्चन्त्वगुंहस स्वाहा। ॐ फलाष्टकं च समर्पयामि। तेन मे सफला वाप्तिर्भवेत् जन्मनि जन्मनि स्वाहा। ॐ ऋतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषस मधुपार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। ॐ हिरण्यवर्णः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत्। ॐ द्यामुदैमां कस्मै देवाय हविषा विधेम पुष्पमालां च धारयामि। ॐ सुवासाः परिवीत आगात् सौश्रेयान् भवति जायमानः तं धीरासः कवय उन्नयन्ति स्वाधयो मनसा देवयन्तः स्वाहा। ॐ युवा सुवासाः परिवीत आगात् सौश्रेयान् भवति जायमानः तं धीरासः कवय उन्नयन्ति स्वाधयो मनसा देवयन्तः स्वाहा। अथ वसोर्धारया सन्ततं जुहुयात्। वसोर्धारा वसोर्धारा भो मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे मश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीलञ्च मे लयश्च मरतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नाभयञ्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे नाञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे स्वाहा। ॐ उद्धाराञ्जुहो दिवसोर्मेधारा सदिति वा एषा भूयते घृतस्य वा एनमेषा धारा मुष्मिन् लोके पिन्वमानोपतिष्ठत आज्येन जुहोति तेजो वा आज्यन्यं तेजो वसोर्धारा तेजस्वैवैस्तेजो वरुन्धेथो कामा वै वसोर्धारा कामानवेवा वरुन्धे स्वाहा। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते स्वाहा। सर्वं परिपूर्णमस्तु वौषट्। पूर्णमदः पूर्णमिदं पूर्णं षट्। पूर्णाहुतिमुहूर्तः सुमुहूर्तोऽस्ति भवन्तो महान्तो अनुगृह्णन्तो सुमुहूर्तोऽस्तु।